स्तोत्रं कीलकं न रहस्यकं न शुक्तं नापि ध्यानं च न न्यासं न च वार्चनं कुञ्जिकापाठमत्रेण दुर्गापाठफलं लभेत् अतिगुह्य त्वरङ्गदेवी देवानामपि दुर्लभम् गोपनीयं प्रयत्नेन स्वयोनिवच्च पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धिं कुञ्जिकास्तोत्रम् उत्तमम् अथ मन्त्रः ॐ श्रुं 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 शं फट् ऐं ह्रीं क्लीं जलोज्ज्वल प्रज्वल ह्रीं ह्रीं क्लीं श्रावय श्रावय शापं नाशय नाशय श्रीं